वाङ्मजस्तु दिग्मजः मानवमजस्तु ब्रह्ममजः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तत्तच्चित्तति सर्वं जगदिदं तद्विदजमेष्टति सर्वं जगदिदं तद्प्रत्येति त्वं भूमिरापो नलो निगौरवः त्वं तत्त्वानि महापदानि त्वं गुणत्रयातीतः देहनित्यं ब्रह्मास्तं रुद्रस्तु विद्रस्तु विष्णुं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्म भूत्तवस्वरो सर राइट करती है तो कैमरा ओके राजाधिराजाय प्रत्यदादिने नमो भजं वै श्रवणाय गुणमहे समे कामान्तावगाहाय मह्यं कामेश्वरो वै श्रवणो ददातु वेदाय वै श्रवणाय महाराजाय नमः सर वन फोटो ओम स्वस्ति श्रीमदखिल भूमंडलालंकारस्य श्रीमदेकामनाथ श्री महादेवी सनाद श्री अस्तिगिरिनाथ दाक्षात्कार परमाधिष्ठान सत्यप्रद्रामांकित कांची दिग्क्षेत्रे शारदामण सुचिदानां अतुलित सुधारणां तिकुलासन कामनी संकुलमति कामलीली ऋषिमंडलानां अवराध दानां चंद्रादिपति शांतिलाभों सकलगुणचक्रदेकाद श्रीकृष्णदेकाद इष्टाने समासनाभिक्तस्यैव चन्द्रसार जयदश श्री श्रीपादानां तदन्ते भगवत्य श्रीवत्ति श्रीपादानां च श्रीपादयोः 65 years Congress. Rajasthan CM Joshi and the Congress CM, he went and visited them on behalf of, but today he has come after 40 years. He's holding this number and people I forgot. He chose him. He said, our oldest congressman should go and सर ओके सर सर 140 सर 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 ಇಲ್ಲಿ ವೈಡ್ ಐತಲ್ಲ ತಾನೆ ಇಲ್ಲ ನಾ 28 ಸರ್ ಈ ಕಡೆ ಸರ್ ಇಲ್ಲಿ ಸರ್ ಓಕೆ ಸರ್ 1 ಸರ್ ಇದು ಇಂಪಾರ್ಟೆಂಟ್ ಸರ್ ಅದಕ್ಕೆ